न विधेयस्त्रिभुवनं न तच्चित्रं तस्मिन् वरिवसि त्वयि त्वच्चरणौ मुखत्यै भवति शिर। अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं सकल्मासः कण्ठे तव न कुरुते न श्रियम विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानैव क्वचिदपि निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखा सपश्यन्निशत्वामितरसुरसा स्मर स्मर्तव्यात्मा नहि वसि सुपथ्यः परिभव महीपादाघाताद्व्रजति सहसा पदं विष्णो राम्यद्भुजपरिघरुग्रो ग्रहगणं मुहुर्लोक्योस्तम्यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणि प्रवाहो वाराम्यः पृषतलदुदृष्टा शिरसि ते जगद्वीपाकारं जलधिवलयं त्यनेनैवोनेयं धृतमहिमदिव्यं तव वपुः ततः क्षोणीयन्ता सतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्को रतचरणपाणिसरैः दिधत्सुस्ते कोऽयं त्रिपुरतृणमाडम्बर विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधिय हरिस्ते सहस्रं कमलबलिं।